श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 33 सर्गः। अथ प्रतिसमादिष्टः लक्ष्मणः परवीरः प्रविवेश गुहां रम्यां किष्किन्धां रामशासनात्। द्वारस्था हरयस्तत्र महाकाया महाबलाः बभूवुर्लक्ष्मणं दृष्ट्वा सर्वे प्राञ्जलयस्थिताः। निःश्वसन्तं तु तं दृष्ट्वा क्रुद्धं दशरथात्मजं बभूवुर्हरयस्त्रस्ताः न चैनं पर्यवारयन्। सतां रत्नमयीं दिव्यां श्रीमान् पुष्पितकाननां रम्यां रत्नसमाकीर्णां ददर्श महतीं गुहाम्। हर्म्यप्रासादसम्बाधां नानारत्नोपशोभितां सर्वकालफलैर्वृक्षैः पुष्पितैरुपशोभिताम्। देवगन्धर्वपुत्रैश्च वानरैः कामरूपिभिः दिव्यमाल्याम्बरधरैः शोभितां प्रियदर्शनैः। चन्दनागुरुपद्मानां गन्धैः सुरभिगन्धिनां मैरेयाणां मधूनां च सम्मोदितमहापथाम्। विन्ध्यमेरुगिरिप्रख्यैः प्रासादैर्नैकभूमिभिः ददर्श गिरिनद्यश्च विमलास्तत्र राघवः। अंगदस्य गृहं रम्यं मैन्दस्य द्विविदस्य च गवयस्य गवाक्षस्य गजस्य शरभस्य च विद्युन्मालेश्च सम्पातेः सूर्याक्षस्य हनूमतः वीरबाहोः सुबाहोश्च नलस्य च महात्मनः कुमुदस्य सुषेणस्य तारजाम्बवतोस्तथा दधिवक्त्रस्य नीलस्य सुपाटलसुनेत्रयोः एतेषां कपिमुख्यानां राजमार्गे महात्मनां ददर्श गृहमुख्यानि महासाराणि लक्ष्मणः। पाण्डुराभ्रप्रकाशानि गन्धमाल्ययुतानि च प्रभूतधनधान्यानि स्त्रीरत्नैः शोभितानि च। पाण्डुरेण तु शैलेन परिक्षिप्तं दुरासदं वानरेन्द्रगृहं रम्यं महेन्द्रसदनोपमम्। शुक्लैः प्रासादशिखरैः कैलासशिखरोपमैः सर्वकामफलैर्वृक्षैः पुष्पितैरुपशोभितम्। महेन्द्रदत्तैः श्रीमद्भिः नीलजीमूतसन्निभैः दिव्यपुष्पफलैर्वृक्षैः शीतच्छायैर्मनोरमैः हरिभिः संवृतद्वारं बलिभिः शस्त्रपाणिभिः दिव्यमाल्यवृतं शुभ्रं तप्तकाञ्चनतोरणं
सुग्रीवस्य गृहं रम्यं प्रविवेश महाबलः अवार्यमाणः सौमित्रिः महाभ्रमिव भास्करः स सप्तकक्ष्या धर्मात्मा यानासनसमावृताः प्रविश्य सुमहद्गुप्तं ददर्शान्तःपुरं महत् हैमराजतपर्यङ्कैः बहुभिश्च वरासनैः महार्हास्तरणोपेतैः तत्र तत्र समावृतम् प्रविशन्नेव सततं शुश्रावमधुरस्वनं तन्त्रीगीतसमाकीर्णं समतालपदाक्षरम् बह्वीश्च विविधाकाराः रूपयौवनगर्विताः स्त्रियः सुग्रीवभवने ददर्श स महाबलः दृष्ट्वाभिजनसम्पन्नाः तत्र माल्यकृतस्रजः वरमाल्यकृतव्यग्राः भूषणोत्तमभूषिताः नातृप्तान्नातिचव्यग्रान् नानुदात्तपरिच्छदान् सुग्रीवानुचरांश्चापि लक्षयामास लक्ष्मणः कूजितं नूपुराणाञ्च काञ्चीनां निस्वनं तथा स निशम्य ततः श्रीमान् सौमित्रिः लज्जितोऽभवत् रोषवेगप्रकुपितः श्रुत्वा चाभरणस्वनं चकारद्यास्वनं वीरः दिशः शब्देन पूरयन् चारित्रेण महाबाहुः अपकृष्टः स लक्ष्मणः तस्थावेकान्तमाश्रित्य रामशोकसमन्वितः तेन चापस्वनेनाथ सुग्रीवः प्लवगाधिपः विज्ञायागमनं त्रस्तः स चचालवरासनात् अंगदेन यथा मह्यं पुरस्तात् प्रतिवेदितं सुव्यक्तमेष सम्प्राप्तः सौमित्रिः भ्रातृवत्सलः अंगदेन समाख्यातः ज्यास्वनेन च वानरः बुबुधे लक्ष्मणं प्राप्तं मुखं चास्योपशुष्यत ततस्तारां हरिश्रेष्ठः सुग्रीवः प्रियदर्शनाम् उवाच हितमव्यग्रः त्राससम्भ्रान्तमानसः किं नुरुत्कारणं शुभ्रू प्रकृत्या मृदुमानसः सरोष इव सम्प्राप्तः येनायं राघवानुजः किं पश्यसि कुमारस्य रोषस्थानमनिन्दिते न खल्वकारणे कोपम् आहरे नरपुङ्गवः यद्यस्य कृतमस्माभिः बुध्यसे किञ्चिदप्रियं तद्बुद्ध्या सम्प्रधार्यासु क्षिप्रमेवाभिधीयताम् अथवा स्वयमेवैनं द्रष्टुमर्हसि भामिनी
वचनैः सान्त्वयुक्तैश्च प्रसादयितुमर्हसि त्वद्दर्शने विशुद्धात्मा न स कोपं करिष्यति न हि स्त्रीषु महात्मानः क्वचित् कुर्वन्ति दारुणम् त्वया सान्त्वैरुपक्रान्तम् प्रसन्नेन्द्रियमानसम् ततः कमलपत्राक्षम् द्रक्ष्याम्यहमरिन्दमम् सा प्रस्खलन्ती मदविह्वलाक्षी प्रलम्बकाञ्ची गुणहेमसूत्रा सलक्षणा लक्ष्मणसन्निधानम् जगामतारा नमिताङ्गयष्टिः सतां समीक्ष्यैव हरीशपत्नीम् तस्था उदासीनतया महात्मा अवाङ्मुखो भून्मनुजेन्द्रपुत्रः स्त्रीसन्निकर्षाद्विनिवृत्तकोपः सा पानयोगाच्च निवृत्तलज्जा दृष्टिप्रसादाच्च नरेन्द्रसूनोः उवाच तारा प्रणयप्रगल्भम् वाक्यं महार्धं परिसान्त्वरूपम् किं कोपमूलं मनुजेन्द्रपुत्रा कस्तेन सन्तिष्ठति वाङ्निदेशे कः शुष्कवृक्षं वनमापतन्तं दवाग्निमासीदति निर्विशङ्कः स तस्यावचनं श्रुत्वा सान्त्वपूर्वमशङ्कितः भूयः प्रणयदृष्टार्थं लक्ष्मणो वाक्यमब्रवीत् किमयं कामवृत्तस्ते लुप्तधर्मार्थसङ्ग्रहः भर्ता भर्तृहिते युक्ते न चैनमवबुध्यसे न चिन्तयति राज्यार्थं सोऽस्मान् शोकपरायणान् सामात्यपरिषत्तारे काममेवोपसेवते समासांश्चतुरः कृत्वा प्रमाणं प्लवगेश्वरः व्यतीतांस्तान्मदोदग्रः विहरन्नावबुध्यते न हि धर्मार्थसिद्ध्यर्थं पानमेवं प्रशस्यते पानादर्थश्च कामश्च धर्मश्च परिहीयते धर्मलोपो महांस्तावत् कृते ह्यप्रतिकुर्वतः अर्थलोपश्च मित्रस्य नासे गुणवतो महान् मित्रं ह्यर्थगुणश्रेष्ठं सत्यधर्मपरायणं तद्वयं तु परित्यक्तं न तु धर्मे व्यवस्थितम् तदेवं प्रस्तुते कार्ये कार्यमस्माभिरुत्तरम् यत्कार्यं कार्यतत्त्वज्ञे त्वमुदाहर्तुमर्हसि सा तस्य धर्मार्थसमाधियुक्तं निशम्य वाक्यं मधुरस्वभावं तारागतार्थे मनुजेन्द्रकार्ये
विश्वासयुक्तं तमुवाच भूयः। न कोपकालः क्षितिपालपुत्रा न चापि कोपः स्वजने विधेयः। त्वदर्थकामस्य जनस्य तस्य प्रमादमप्यर्हसि वीरसोढुम्। कोपं कथं नाम गुणप्रकृष्टः कुमार कुर्यादपकृष्टसत्त्वे। कस्त्वद्विधः कोपवशं हि गच्छेत् सत्त्वावरुद्धस्तपसः प्रसूतिः। जानामि कोपं हरिवीरबन्धोः जानामि कार्यस्य च कालसङ्गम्। जानामि कार्यं त्वयि यत्कृतं नः तच्चापि जानामि यदत्र कार्यम्। तच्चापि जानामि यथा विषह्यम् बलं नरश्रेष्ठ शरीरजस्य। जानामि यस्मिंश्च जने बद्धं कामेन सुग्रीवमसक्तमद्य। नाकामतन्त्रे तव बुद्धिरस्ति त्वं वै यथा मन्युवसं प्रसन्नः। न देशकालौ हि न चार्थधर्मौ अवेक्ष्यते कामरतिर्मनुष्यः। तं कामवृत्तं मम सन्निकृष्टं कामाभियोगाच्च विमुक्तलज्जं। क्षमस्व तावत्परवीरहन्तः त्वद्भ्रातरं वानरवंशनाथम्। महर्षयो धर्मतपोभिरामाः कामानुकामाः प्रतिबद्धमोहाः। अयं प्रकृत्या चपलः कपिस्तो कथं न सज्जेत सुखेषु राजा। इत्येवमुक्त्वा वचनं महार्थं सा वानरी लक्ष्मणमप्रमेयम्। पुनः सखेलं मदविह्वलाक्षी भर्तुर्हितं वाक्यमिदं बभाषे। उद्योगस्तु चिराज्ञप्तः सुग्रीवेण नरोत्तमा। कामस्यापि विधेयेन तवार्थप्रतिसाधने। आगता हि महावीर्याः हरयः कामरूपिणः कोटिशतसहस्राणि नानानगनिवासिनः। तदागच्छ महाबाहो चारित्रं रक्षितं त्वया। अच्छलं मित्रभावेन सतां दारावलोकनम्। तारया चाप्यनुज्ञातः त्वरया चापि चोदितः प्रविवेश महाबाहुः अभ्यन्तरमरिन्दमः। ततः सुग्रीवमासीनं काञ्चने परमासने महार्हास्तरणोपेते ददर्शादित्यसन्निभम्। दिव्याभरणचित्राङ्गम् दिव्यरूपं यशस्विनं दिव्यमाल्याम्बरधरं महेन्द्रमिव दुर्जयम्। दिव्याभरणमालाभिः प्रमदाभिः समावृतं संरब्धतररक्ताक्षः
बभूवान्तकसन्निभः रुमां तु वीरः परिरभ्य गाढम् वरासनस्थो वरहेमवर्णः ददर्श सौमित्रिमदीनसत्त्वम् विशालनेत्रः स विशालनेत्रम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 33 सर्गः।